నమస్కారం, వెల్కమ్ టు ఐ డ్రీమ్ మన సంస్కృతి కార్యక్రమానికి స్వాగతం. మన సంస్కృతి కార్యక్రమంలో భాగంగా ఈరోజు నేనైతే హైదరాబాద్ పాత బస్తీ ఆసిఫ్ నగర్లో ఉన్న టెంపుల్ దగ్గరికి అయితే వచ్చేసాను. ఇక్కడ కొలువై ఉన్న స్వామివారు శ్రీ ఓంకారేశ్వర రాజరాజేశ్వరి సహిత స్వామివారు. మరి ఇక్కడ మనకు ముఖ్యంగా ఈ ఆలయం వచ్చేసి సుమారుగా 1000 సంవత్సరాల పైబడిన ఆలయంగా చెప్పడం జరుగుతోంది. అదేవిధంగా ఇక్కడ శివుడు ఓంకారేశ్వరుడుగా, అమ్మవారు రాజరాజేశ్వరి దేవిగా, అదేవిధంగా వాళ్ళ సంతానమైనటువంటి గణపయ్య సుబ్రహ్మణ్య స్వామి కూడా ఇక్కడ కొలువై ఉన్నారు. వారితో పాటు ముఖ్యంగా మనకి శివుడి ముందర నందీశ్వరుడు, ఆ తర్వాత క్షేత్రానికి క్షేత్ర పాలకుడుగా కాలభైరవ స్వామి ఉంటూ ఉంటారు. అదేవిధంగా ఇక్కడ మనకు క్షేత్రానికి పాలకుడిగా మనకు ఆంజనేయ స్వామి హనుమంతుల వారు కొలువై ఉన్నారు. మరి ఆలయం లోపలికి వెళ్ళి ఆలయానికి సంబంధించిన విషయాలన్నీ కూడా తెలుసుకునే ప్రయత్నం చేద్దాము. శివాయ. ब्रह्ममुरारि सुरार्चितलिङ्गं निर्मलभासित शोभितलिङ्गं जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं, तत्प्रणमामि सदा शिवलिङ्गम्. करुणाकरलिङ्गं रावणदर्प विनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्. देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं, तत्प्रणमामि सदा शिवलिङ्गम्. नमो रुद्राय विष्णवे पाहि. ओम नमो भगवते रुद्राय. वाम ओम पुष्परांग रुद्राय नमः. यत्र पुष्पस्थितं देवं सर्वव्यापिनीश्वरं यल्लिंगं बोले नित्यकाराय नमो नमः. ओम भूर्भुवस्सुवः. ओम यं यो रुद्रो अग्नौ यो अप्सुयोषधीषु यो रुद्रो विश्वाभुवनाविवेशतस्मै रुद्राय नमो अस्तु. ओम नमो भगवते रुद्राय. यं ओम ऊर्ध्वांग रुद्राय नमः. अथ पंचमुखध्यानम्. ओम नम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्. संवर्ताभितरित्प्रदीप्तगणकं वस्वद्भिरेयो वयं गम्भीरध्वनिसामवेदनकं ताम्राधरं सुन्दरम् अर्धेन्दुज्जुलोलविङ्गलजटाभारप्रबद्धवरगं वन्दे सिद्धसुरासुरेन्द्रमिदं पूर्वमुखं शोभिनः. ओम नमो भगवते रुद्राय. नमो पूर्वमुखाय नमः. ओम मम अघोरेभ्यो घोरेभ्यो घोरघोरतेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुद्ररूपेभ्यः कालाभ्रभ्रवरान्
नीलाञ्जनसुजनव्याप्तलिङ्गेक्षणं करणोद्भासितभोग्यमस्तकमणिप्रोद्गेन्द्रौष्ट्राङ्कुरं सर्पप्रवदकवालशक्तिशकलं व्यागीरसंशेखरं वन्दे दक्षिणमेश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय ॐ दक्षिणमुखाय नमः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वमां भवोद्भवाय नमः प्राणेयाचलबिन्दुकुन्दधवलं गोक्षीरभेन प्रभं भस्माभ्यक्तमलङ्गदेहदः ज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपदैरभ्यर्चते योगिभिः स्थानोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय शिं ॐ पश्चिममुखाय नमः ॐ वां वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः मुहुरं कुङ्कुममन्दिरं सुजलकं व्यापाण्डगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसग्नकरणोत्फलं दिग्धं बिम्बबलाधरं प्रहसितं नीलालकालंकृतं वन्दे पूर्णशशाङ्कमण्डलनिभं ब्रह्मणस्योत्तरम् ॐ नमो भगवते रुद्राय ॐ उत्तरमुखाय नमः ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा अस्तु सदा शिवो प्रगुरेतरं परतरं षट्रं शरद्वात्मकं तस्मादत्तमदत्तमक्षरमिदं ध्येयं सदा योगिभिः ओंकारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यातिदेवयम् ॐ नमो भगवते रुद्राय यम् ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पादु दक्षिणे पादु शङ्करः पश्चिमे पादु विश्वेशो नीलकण्ठस्ततोत्तरे ईशान्यां पादु मे शर्वोः आग्नेयां पार्वतीपतिः नैऋत्यां पादु मे रुद्रो वायुव्यां निर्लोहितः ऊर्ध्वे द्रोदरः पादधराय महेश्वरः सर्वतः पादशङ्करः नारुद्रो रुद्रमर्चयेत् व्यासपूर्वकञ्जमहोवासनाभिषेकविधिं व्याख्यास्यामः याते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तरुवाचिन्तवयागिरिहन्ताभिजाकशीः शिखायै नमः अस्मिन् महत्यर्णेन्दरिक्षे भवानि श्रीरामसहस्रयोधने वधन्वान् जन्मसि शिरसे नमः भूम्या श्रीशाकुं सहस्रयोधने वधन्वान् जन्मसि नलाणाय नमः अकुंसश्रुषद्वसुरन्तरिक्षदद्भोता वेदिषदतिथिर्द्वरो नसतु मृषन्वरसतु सद्यो मसदब्जा गोचारदजाद्विजानपुंहत् भ्रवोर्मध्याय नमः त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविरुं घनामृत्योरुक्षीरवावदात् नेत्राभ्यां नमः नमः श्रुत्याय च मुख्याय च नमः काट्याय च वीर्याय च नमः सूर्याय च रस्याय च नमो नाद्याय च वीरहिताय च कर्णाभ्यां नमः मानस्तोकेतनये मानाय शिवा गौघोषवा श्रीशुरीर्षः वीरान् मानोर्द्रभावजमोदहिर्षमस्तो नमसामधेमने नासिकायै नमः अवदत्यधनस्तकं सहस्राक्षशते सुधे इषिभिर्यानां मुखा शिवोरस्वरा भव मुखाय नमः नीलग्रीवाश्रिकण्ठाय शर्वाधाक्षवाधवाः देशातु सहस्रयोजने वधन्वान् जन्मसि कण्ठाय नमः नीलग्रीवाश्रिकण्ठाय वगुरुद्रावश्रिताः देशातु सहस्रयोजने वधन्वान् जन्मसि उपकण्ठाय नमः नमस्ते अस्त्वाजधाय नारदाय धृष्णवे वाभ्यामतते नमो बाहुभ्यां तव धर्मणे बाहुभ्यां नमः याते हे निर्मी धृष्टभास्ते भोपदे नमः तयास्मान् विश्वदस्त्वमे क्षया परिभुजा उपबाहुभ्यां नमः ये तीर्थानि प्रददति सुगावन्दोलेभ्यः येषां सहस्रयोजने वधन्वान् जन्मसि हस्ताभ्यां नमः सद्यो जातप्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वमां भवोद्भवाय नमः अंकुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो सर्वभूतनमनाय नमो मनोन्मनाय नमः दक्षिणेभ्यां नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वजनमेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः सत्पुरुषाय विद्महे महादेवाय धीमहि प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सुरात्मको अनिष्टिकाभ्यां नमः नमो वर्तिकेभ्यो देवानां हृदये नगेभ्यो नमो जन्मद्गेभ्यो नमानिरथेभ्यो नमाविवद्गेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च नमो विरूपेभ्यो विश्वरूपेभ्यश्च पुरुषाभ्यो नमः नमस्तक्षभ्यो दकारेभ्यश्च नमो नमः कुलालेभ्यः कर्वारेभ्यश्च नमः
कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेलेभ्यः पशूनां पतये नमः पार्श्वाभ्यां नमः विद्युद्धनः कवर्दिनौशल्यो वानवाकुम्भुता अनेशन्नस्येषवाभरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भस्ववर्तनाग्रे भूतस्य जातः पतिरेकासीत् सदाधारपृथिवीन्द्यामदेवाङ्गस्मै देवाय अभिषाविधेम नाभ्यै नमः एकष्टमशवदमशिवोरस्वना परमे वृक्षाय सन्निधाय कर्मसानासर्विणागम्यप्रदागहि कट्टे नमः हे भूतानामधिपतयो विजिगासक्कवर्तिनः तेषागुं सहस्रयोजनेव धन्वाजन्मसि गुह्याय नमः येषु विद्यन्ति वान्त्रेषु दोषनादौ तेषागुं सहस्रयोजनेव धन्वाजन्मसि अण्डाभ्यां नमः शशिराजातवेदाः अक्षरं परमं पदं वेदा अकुशरोत्तमं जातवेदशेषरसिवाता ब्रह्मभोद्भवस्वरो अपानाय नमः मानवर्भगं मानक्षन्तभगवानौक्षजं मानवधेर्पितर्मोदवापरं प्रियावानस्तर्वोरुद्ररीशः पूर्वोभ्यां नमः रुद्रभागस्तञ्जुषस्वदेनावदेन परोमोजवतो देख्यवेदङ्गाभिराकहस्तकृत्तिवासाः जानुभ्यां नमः सगुंसृष्टजित्सवभावोहजद्योत्थन्वाकृतिहिताभिरस्ताः बृहस्पते परिदीयार्धेन रक्षोहावित्रागुम्भवाधवानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं जगत् सर्वोर्केशरुद्रस्तस्मै रुद्राय नमोऽस्तु बुल्बुल्भाभ्यां नमः एवधाम्पतिरक्षरैर्वृदायुक्तितः तेषागुं सहस्रयोजनेव धन्वारजन्मसि पादाभ्यां नमः अध्यवोचदधि वक्ता प्रथमो दैव्याभिषेको अहेकश्चतर्वान् जम्भयन् सर्वाश्रयावधान्यः कवचाय नमः नमो किल्पिने च कवचने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तुरीलग्रीवादिसहस्राक्षाय मीढुजे अधोजे सतत्वारोहन्तेभ्यो नमः तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वं भयोरार्तिजोर्ज्याम् यास्मेऽस्मेजवपराधाभगवोप अस्त्राय भट य एतावन्तश्च भूयागुं सश्रुतिशोर्द्राविदस्थिरे तेषागुं सहस्रयोजनेव धन्वार्जन्मसि इति दिग्बद्धः ॐ नमो भगवते रुद्राय नमस्कारं यसेत ॐ मूर्धे नमः नासिकाय नमः ॐ ललाटाय नमः ॐ मुखाय नमः तं कण्ठाय नमः ॐ हृदयाय नमः तेन दक्षिणहस्ताय नमः गुरुवामहस्ताय नमः ब्राह्मणाभ्यै नमः यं पादाभ्यां नमः सद्योजातं प्रपद्यामि सद्योजातवरवे नमो नमः भवे भवेनादि भवे भवस्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रबधनाय नमः सर्वभूतबलाय नमो मनोन्मनाय नमः ऊरु मध्यमाभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः प्रलयाय नमः पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मूर्धे नमः अस्य श्रियं सभापुत्रस्य आत्मार्षिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसमन्त्रप्रसादसिद्ध्यर्थे हंसमन्त्रजपे विनियोगः हंसाम् अंकुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं मध्यमाभ्यां नमः हंसैर्माणिकाभ्यां नमः हंसूं कनिष्ठिकाभ्यां नमः हंसः करतलकरकृष्णाभ्यां नमः हंसां वजयाय नमः हंसीं शरदे स्वाहा हंसूं शिखायै वषट् हंसैं कवचाय हंसौं नेत्रत्रयाय वषट् हंसः अस्त्राय भट भूर्भुवस्वरो विधिदिग्बन्धः ध्यानं गवागमस्थं गगनादिशून्यं च ध्रुवदीपं दिव्यापः श्यामिते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देवातनः त्यजेतज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंसयो ब्रूयात् हंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा संपुटमारहेत् इन्द्रादीं दीक्षविन्यस्य ॐ भूर्भुवस्वः ॐ ॐ त्रातारविन्द्रमवितारविन्द्रगुं हवे हवे स्वः पुंशोरविन्द्रगुं ओयेन शुक्रं पुरोहोतरिन्द्रग्रस्वस्तिरो भगवधात्मित्रः ॐ नमो भगवते रुद्राय ॐ ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्वः ॐ तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेतो वजासीषः यजिष्ठ
वन्यतमश्वजालो विश्वाद्वेषाध्ये चिच्छक्ते नमः मायाहिते नमः क्रियाहिते नमः दुर्गाय नमः दुर्गमदे नमः क्षं क्षेत्रवालाय नमः तन्मध्ये श्वेतदीपाय नमः श्वेतदीपमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्य हस्तात् रत्नसिंहासनाय नमः रत्नसिंहासनमध्ये श्री सांगसपरिवार श्री ओंकारेश्वर स्वामिने नमो नमः गंगात्रयम्बकनिष्ठामुद्रान्तर्शयित्वा त्रयम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविबन्धनाद्योर्मुक्षीयवामदातु इति स्थावरमुद्रान्तर्शयित्वा ओम तरंग पंचामृतम् सद्योजातं प्रपद्यामित्यावाहनं समर्पयामि अक्षत्रवेदि सद्योजाताय वै नमो नमः आसनं समर्पयामि भवे भवेना पादयोः निचलने पाद्यं समर्पयामि अति भवे भवस्वमा हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः इति आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् अभिषेकम् ओम नीलतुटे आपोजिष्ठावय भवस्तार ऊर्जेदधातन महेरना यक्षसे योपश्चिपदघोरचतुश्च भार्यतेनः उषदेव मात्रः तस्मारिङ्गवामभोजस्य क्षया जिन्मथ आपो जनयथातरः शुद्धोदकस्नानं समर्पयामि अने పంచామృతం రెండు వారాలు చెప్తాం రుద్రము 8 మంది ఉన్నారు కాబట్టి మనం తొలగసారిగా చెప్పాల్సింది మీరు కూడా సరే నేను దీపించుకొని వచ్చేస్తాను రుద్రం వరకు ఆపించి వచ్చేస్తాను రెండు సార్లు రుద్రం ओम शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थमक्षदानि समर्पयामि श्रेष्ठाय नमः श्रेष्ठाय नमः समर्पयामि रुद्राय नमः आभरणार्थमक्षदानि समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः इत्यक्षदान् समर्पयामि कलविकरणाय नमः पुष्पं समर्पयामि बिल्वदलं समर्पयामि अक्षत्रवेदि बलाय नमः धूमार्घ्यमयं भावनया बलाय नमः द्वाग्रं बलप्रवणाय नमः दीपं दर्शयामि नमोन्मनाय नमः ओम वृक्ष्य बहिष्का वृदिगाक्षमृदिगाक्षमृदिगाक्षाय नमः सत्यवर्तनयामि अवतमस्तोम కొబ్బరికాయలు కావాలంటే చెప్తున్నాను కొబ్బరికాయలు కావాలంటే वृक्ष्य बहिष्का नमः सत्यवर्तनयामि अवतमस्तोम समसि स्वाहा ओम प्राणाय स्वाहा अपाराय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पाणिधान उदाधान सूत्रं समर्पयामि शुद्धोदकस्नानं शुद्ध आचमनीयं समर्पयामि हर नमः पार्वतीपतये हर हर महादेव हर भोला शंकर भगवान की जय तत्पुरुषाय विद्महे वायुं समर्पयामि पशुपतये देवस्य पत्न्यै नमः नन्द्यावर्तं समर्पयामि रुद्रस्य देवस्य पत्न्यै नमः पादं समर्पयामि रुद्रस्य देवस्य पत्न्यै नमः बृहती विष्णु समर्पयामि भीमस्य देवस्य पत्न्यै नमः करवीरं समर्पयामि महादेव देवस्य पत्न्यै नमः द्रोण विष्णु समर्पयामि तर्पणामि पंचामृत स्नानम ओम आप्याय स्वसवे तुते विश्वतस्तो भवस्त्रियं अवाजस्य संगते सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवे राज भवे भवस्वमात् भवोद्भवाय नमः श्री ओंकारेश्वर स्वामिने नमः क्षीरस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं शुद्धाचमनीयं समर्पयामि ओम दधिक्रावण्णो आकाशं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरप्रणायुं शिकारिषतु वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय
शुद्धाचमनीयं समर्पयामि ॐ शुक्रवसि ज्योतिरसि तेजोसि देवो वत्सविदो सुधात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अघोरेभ्यो दघोरेभ्यो बुधो नघोरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ओंकारेश्वरस्वामिने नमः आज्यस्नानं समर्पयामि आज्यस्नानानन्तरं शुद्धाचमनीयं समर्पयामि मृतायते मधुक्षरन्ति सिन्धवः माध्येन सन्तोषधीः मधुनक्तमुतोषसि मधुवत्पार्थिवकुम्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वेर्यावो भवन्तु नः विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओंकारेश्वरस्वामिने नमः मधुस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि ॐ दिव्याय जन्मने स्वादुरिन्द्राय सुहवे नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाकुम्भदाभ्यः ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो राजराजेश्वरी समेत श्री ओंकारेश्वर स्वामिने नमः शुद्धाचमनीयं समर्पयामि ॐ या फलिनेर्या फलपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदयात् स्वं महतः पशुपतये नमो नमः फलोदकस्नानं श्री ओंकारेश्वरस्वामिने नमः फलोदकस्नानं समर्पयामि फलोदकस्नानानन्तरं पुनः शुद्धाचमनीयं समर्पयामि आभोजिष्ठावयो भवस्थानोर्जेधादनं महेरणाजिक्षते योपश्यवतपौरदस्य भाजेतेनः उषतीरे मातुघातस्वाहञ्जमावः यस्य क्षमेन आभोजन यथा आभोजन यथा जनः अनेना महान्यास पारायणेन भगवान् सर्वात्मकः सर्वं श्री श्री ओंकारेश्वर स्वामी देवता प्रीतास्त संप्रसन्ना वरदा तदंगा पूर्व संकल्पानुसारेण पूर्वोच्चदेवं निष्ठायां शब्दौ परमेश्वरप्रतिष्ठा प्रवेश प्रीत्यर्थं पूर्व संकल्पानुसारेण अन्योन्य सहायेन 11 वार रुद्राभिषेचनं करिष्ये అందరూ రుద్రం చెప్పేవాళ్ళందరూ రుద్రం చెప్తారు మంచిగా ఒకే పని సరే రెండు అక్షంతలు వేయండి మొదలు ఓం సద్యోజాతం ప్రపద్యామి రుద్రా శ్రీ రుద్ర సూక్త ప్రకటిత విభవాఖ్యం ఓం మే ప్రియంచ మే కామశ్చ మే కామశ్చ మే సౌమనశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వస్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణంచ మే ధర్తాచ మే ధర్తాచ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వంచ మే మహశ్చ మే సంవిశ్చ మే జ్ఞాత్రంచ మే సూశ్చ మే ప్రసూశ్చ మే శీరంచ మే భగశ్చ మృతంచ మే మృతంచ మే యక్ష్మంచ మే నామయశ్చ మే జీవాదుశ్చ మే దీర్ఘాయుత్వంచ మే నమిత్రంచ మే భయంచ మే సుఖంచ మే శయనంచ మే సూషాచ మే సుదినంచ మే ఓం నమో ఓం నమో నిశాంతి శాంతిః ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాయ రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః నమః ఈశ్వరుభ్యో నమో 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 మృగైభ్యశ్చ నమో నమః శ్వభ్యశ్వపతిభ్యశ్చ నమః నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతయే చ నమో
नीलग्रीवाय श्रीकण्ठाय च नमः कवर्तिने च द्युक्तकेशाय च नमः सहस्राक्षाय च शरधन्वने च नमो गिरिशाय च श्रीविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संप्रभने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्र्याय च शीघ्राय च नमः पूर्याय च वस्वन्याय च नमः स्रोतस्याय च द्वित्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रथमाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वाध्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च साम्याय च नमो मर्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च श्रद्धाय च नमः शूराय च वभिन्नते च नमो वर्मिणे च वरूथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हर्म्याय च नमो कृष्णवे च प्रपुषाय च नमो भूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वक्त्राय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैकुण्ठाय च नमः कूप्याय च भृत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च नव्याय च नमो वाद्याय च वेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 कालहर कष्टहर दुःखहर दोषहर दारिद्र्यहर सर्वपापहरोम हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्कराय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाद्याय च नमः षष्ट्याय च प्रेम्याय च नमः सिगत्याय च प्रभाक्याय च नमः विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशावृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थेरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो नमः पार्वतीपतये हर हर महादेव हर अस्य जवानस्य सर्वापमर्त्यर्नश्यत्वायुर्वर्धताम् अग्ना विष्णो सजोषसे मा वर्धन्तु वायुरः यं वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च माधीतञ्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मोजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनूश्च मे संस्म च मे वर्म च मे ज्ञान च मे स्थानि च मे परोगुंश्च मे शरीराणि च मे ज्येष्ठं च
आधिपत्यं च मे मन्यश्च मे भावश्च मे वश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे अश्वा च मे द्राढ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे दृश्यमानं च मे सूक्तं च मे सुहृदं च मे वित्तं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुभदं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रीश्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्वं च मे स्तूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मरुतं च मे मृगं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सुदा च मे वयश्च मे रसश्च मे भुजं च मे मधु च मे सद्भिश्च मे सपीतिश्च मे कृशश्च मे वृष्टिश्च मे जैत्रं च मौभिद्यं च मे विश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षतिश्च मे पूयवाश्च मे नं च मे क्षुच्च मे भूयश्च मे यवाश्च मे मासाश्च मे तुलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामालाश्च मे नीवाराश्च मे अश्वाश्च मे मुद्रिकाश्च मे जलश्च मे पर्वताश्च मे स्थिराश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्रीसञ्च मे त्रिभुश्च मे श्यामञ्च मे लोहञ्च मे तिश्च मापश्च मे विरुधश्च औषधयश्च मे कृष्णभक्षञ्च मे कृष्णभक्षञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेमश्च मैरिश्च मे गतिश्च मे अदिश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे भूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे अश्विनौ च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे द्यौश्च महीन्द्रश्च मे जश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे लाभ्यश्च मे हिमदश्च मे वागुंसुश्च मे अन्तर्यामश्च महीन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्त्री च माग्रयश्च मे वैश्वदेवश्च मे पर्वश्च मे वैश्वानरश्च मरुदुग्रहाश्च मे दिग्राह्याश्च महीन्द्राग्यश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे महेन्द्रश्च मादित्यश्च मे सावित्रश्च मे साविस्वतश्च मे पौष्टश्च मे पातिपतश्च मे हार्योजनश्च मे विद्मश्च मे हरणवः पार्वती पदे हर हर महादेव। जय बोलो राजराजेश्वरी समेत श्री ओंकारेश्वर भगवान की जय। हर नमः पार्वती पतये हर हर महादेव। वामदेवाय नमः स्नानं समर्पयामि। ज्येष्ठाय नमः वस्त्रं समर्पयामि। श्रेष्ठाय नमः इति उपवीतं समर्पयामि। यज्ञोपवीतधारणानन्तरं शुद्धाचरणं समर्पयामि। रुद्राय नमः आभरणानि समर्पयामि। कालाय नमः गन्धं समर्पयामि। कलविकरणाय नमः बिल्वदलं समर्पयामि। बलाय नमः धूपं भावयामि। बलप्रमथनाय नमः दीपं दर्शयामि। सर्वभूतगमनाय नमः नैवेद्यम्। रोक्ष्यावरिहिच्यावनरेगाक्षवनरेगाक्षवनरेगाक्षाय नमः। सत्यं त्वर्तेन वरञ्जयामि। अमृतवस्तु अमृतोपस्रमसि स्वाहा। ओम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम ज्ञानाय स्वाहा। ओम दानाय स्वाहा। नैवेद्यं निवेदयामि। मनोन्मनाय नमः ताम्बूलं समर्पयामि। अघोरेभ्य इति नीराजनम्। अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु सर्वेभ्यः।
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। वेदोक्त दिव्य स्वर्ण मंत्र पुष्प सहित आत्मप्रदक्षिणस्कारान् समर्पयामि। अनेन प्रथम द्वितीय तृतीय चतुर्थ पंचम षष्ठ सप्तम वार रुद्राभिषेचनेन भगवान् समाप्तः सर्वं श्री परमेश्वर ओंकारेश्वर स्वामी देवता अर्पणमस्तु। तदंग अष्टम नवम दशम एकादश संपूर्ण वार रुद्राभिषेचन कर्म करिष्ये। निकिरित विलोहित नमस्ते अस्तु भगवान्। हर नमः पार्वतीपतये हर हर महादेव। चंडीश्वराय नमः इति निर्माल्यं विसृज्य सद्यो जातं प्रपद्याविद्यावाहनं समर्पयामि। सद्यो जाताय वै नमो नमः आसनं समर्पयामि। भवे भवेन पादयोः पाद्यं समर्पयामि। अति भवे भव स्ववां हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः इति आचमनीयं समर्पयामि। वामदेवाय नमः स्नानम्। शिवाय नमः। शिवाय नमः। ओम शिवाय नमः। ओम शिवाय नमः। ओम रुद्राय ओम नमस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्तियोर्ज्याम् याश्च ते हस्तैषवपराता भगवो वप अवदत्यधनुस्त्वकं सहस्राक्षशतस्वायुधायानातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैषुधिस्तवारे अस्मन्निधिराय नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च कगल्भाय च जगन्याय च बुद्धियाय च नमस्तोभ्याय च प्रतिसव्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च साम्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेनाय च आतुरताय च नमः शूराय चावभिन्दने च नमो वर्मिणे च वरोदिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुग्ध्याय च धन्याय च नमो विष्णवे च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमः ईक्ष्णीषवे च ईशने च नमः स्वायुधाय च सुधन्वने च श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च नमस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 कालहर कष्टहर दुःखहर दोषहर दारिद्र्यहर सर्वपापहरो हर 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 नमः सोमाय जरूरे वधाय च नमो हन्त्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च वयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाभ्याय च नमः षष्ट्याय च पेह्याय च नमः सिकत्याय च प्रभाग्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगोशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्तल्भ्याय च गेह्याय च ममुपहत्तमुग्रम् मृडाचरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव वन्तु सेनाः
परिणो रुद्रस्य हेतुर्वर्णक्तु परित्येषस्य दुर्मतिरघायोः अवस्थिरामघवत्यस्तरुष्ममेढस्तोकाय मेढस्तव शिव तव शिवो नः सुमरा भव परवे वृक्षायुधं निधाय कृत्यम् आचर पिनाकं बिभ्रदागहि विकरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मिन्निव बन्धुताः सहस्राणि सहस्रधा बाहोस्तव हेतयः दासावीशालो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषागौ सहस्रयोजने वधन्वानि जन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रितिकण्ठ शर्वाधाक्षवाचराः नीलग्रीवाश्रितिकण्ठादिवगुं ये अन्येषु विविध्यन्ति पात्रेषु पिबधो जनान् ये पदाम्बधिरक्षयैलमृदायुव्युधः ये तीर्थानि प्रचरन्ति सृगावन्दो निषङ्गिणः ये तावन्दष्टभूयागुंसष्टदशो रुद्राविदस्थिरे येषागौ सहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषमस्तेभ्यो प्राचेर्दश दक्षिणादश प्रतीचेर्दशोदीचेर्वृद्धानञ्च मे गृहाश्च मे सुतश्च मे पुरोडाश्च मे पचदाश्च मे भृदश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे धिक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्ताम् ऋक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे अर्जुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्स तुर्यवाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च मे उक्षा च मे वसा च वर्षभश्च मे वेहच्च मे नड्वाच्च मे धेनुश्च मे आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रैर्यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च शुभश्च मूर्धा च व्यश्चयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च विश्वे देवासु तवाचः पृथिवीमाथर्वावाहिगुंसीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवरिष्यामि मधुमती देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यः कामे अस्मिन् मयि देवा द्रविणमायजन्त मय्याशीरस्तु मयि देवहूतिः दैव्या होतारावनिषन्त पूर्वे इष्टास्यामतनुवासु वीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्यान् मनसो मे अस्तु येनो मानिगां कथमर्चनाहं विश्वे देवासो अधिवोचतानि देवी षडर्वेरुरुणः कृणोत विश्वे देवास वीरयध्वम् मास्महि प्रजया मातनोभिर्वारधामद्विषते सोमराजन् अग्निर्मन्युं प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहि नस्त्वम्
प्रत्यञ्जोयन्तु निगुतः पुनस्ते महिषा चित्तं प्रबुधा विनेशतो धाता धातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमातिशाहम् इमै यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानं यर्थात् रव्यजानो महिषः शर्वयगुं सदस्मिनु हवे पुरुहूतः पुरुक्षो सनः प्रजायै हर्यश्वमृडये ग्रमानो रीरिषो मापराता येन सपत्तापते भवन्द्विन्द्राग्निभ्यामवबाधमहेता చేస్తుండండి మంత్రాలు చెప్తుంటాం ఓం తత్సంయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞవసే దైవీ స్వస్తిరస్తురః स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे शान्ति शान्ति शान्तिः साक्यामदा सवार्यं त्वया युजा संस्कृतेन सा शाश्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विषयीलते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीहि मन्यो तपसस्तवीयान् तपसा युजाभिजहि शत्रूणो पवित्रः वृत्रः दस्यः च विश्वावसून्या फलाकरुणः त्वं हि मन्याभिभूत्योजा स्वयम्भूर्भावो अभिमातिशाहः विश्वचर्षनिस्सहोरिस्सः वानस्वा सोजः प्रतरा सुधीः अभागः सन्नपरेतो अस्मितवक्रत्व सविशस्य प्रजेतः मन्योर्क्रदुर्जहीलाः स्वातनोर्पलतेजायवेहि भयन्ते अस्म्युपमे यर्वाङ्गुरीचीरः सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्स्वहन भदस्यो नृतमोऽध्यापेः अभिप्रैः दक्षिणतो भवावेधा वृत्राणि जङ्घना बभूरि यहोविते धरुणं मध्वो अग्रमुभा उपां सुप्रथमापि भावान् त्वया मन्यो सरथमार्जन्तो हर्षवानासो धृषितामरुत्वः दिग्मेशवायुधा संशिशानाभिप्रयं तुडरो अग्निरूपाः अग्निरिव मन्यो द्विषितः सहस्रसेनानीर्णः सुहुरेहूतयेधि हत्वा यशत्रोन्विभजस्व वेदोजो विवादो विमृधोऽनुदस्व सहस्वमन्योऽभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रूणो उग्रं ते पाजो नन्वाररुद्धे वशीवशन्नयस एकचत्वम् एको बहूनामसि मन्यमीलितो विषं विषयुधये संशिशाधि अकर्तर्त्वया युजावयन्त्यमन्तं घोषं विजयाय कृण्महे विजेशकृदिन्द्र इवानवब्रवो स्वागं मन्याभिभाभवेह प्रियन्ते नाम सहरे गृणीमसि विद्वातवत्सय्यता बभूथा आभूत्या सहजा वज्रसायकसहो ओ बिभर्ष्य विभूत उत्तरम् कृत्वा नो मन्यो सह मेध्ये धीमः धनस्य पुरुहूत संसृजि संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधाना हृदयेषु शत्रवः पराजितासो अपनिरयन्तात् धन्वनागा धन्वना जिञ्जयेम धन्वना दीप्राः समदोजयेम धनुःशत्रोरवकामं कृणोति धन्वना सर्वाः प्रतिशो जयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्णोति व्यभयन्नोऽस्तु शिवादिशः प्रतिश उत्तिशो रापो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः अन्तरिक्षं महित्वा उपस्थेते देव्यति ते ग्रिमन्नादमन्नाध्यायादधे आयङ्गौः पृष्टिरक्रवेदसरन्मातरं पुनः वितरं च प्रयन्स्वः त्रिगुंशद्धावविराजति वाग्पदङ्गाय शिश्रियन् प्रत्यस्य वहद्युभिः अस्य प्राणादपालद्यन्तश्चरतिरोचना व्यख्यन्वहिषस्वः यद्वा क्रुद्धः परो मपमन्युनायतवत्या सुकल्पमग्ने दत्तमपुरस्थोद्दीपयावसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदर्भसे आदित्या विश्वेदत्तेवा सपसवष्टसमाभरन् मेदिनी देवी वसुन्धरा सात्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां सोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री आनो देवी मह्यङ्गी महोधरणी महोद्यनिष्ठलो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिजयः
वायुमती जलसेनी स्वयं धाराजा सत्यं वो परिमेधिनी सोपरिषत्तन्याय विष्णुपत्नी मयीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धराः प्रचोदयात् श्रोणामृतस्य गोपां पुण्यामस्यापुषुषो विवाचम् महीं देवीं विष्णुपत्नीमजोजां प्रतीचैवेलागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं दक्षिणोनेतिश्रवैक्षमाना पुण्यग्श्लोकै यजमानाय गृह्णवती स्योरा पृथिवीभवा वृक्षराजिवेशरी यच्छानः सर्वसप्रधाः अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता मेदिनी माता सावित्री गायत्री जगत्युर्वी पृथ्वी बहुला विश्वभूता कटवाकाया सत्येति वसिष्ठः विपुषशालीयफलाढ्ये पारिजाततरुशोभितमूढे स्वर्णरत्नमणिमण्डपमध्ये चितये सकललोकधरित्री श्यावां चरित्रां नवरत्नभूषितां च सर्वभयां सुन्दरवयोधरान्विताम् इन्दीवराक्षीं नवशालिमञ्जरीं सुखं दधाना शरणं भजामहे सक्तुमिव नितरुणापुनन्तो यत्र धीरा वरसा वाचवक्रता अत्रासखाजसख्यार्जार्दे भद्रेशा लक्ष्मीर्निहिताधिवाची वाजेभिर्वाचिनीवती धीरापवित्र्यवतू निरक्षत्येकवदे द्विवदे साधु निष्पदे अष्टापदे नवपदे बभूषे सहस्राक्षरा परमेभ्यो चक्रमे त्रेधानिदधे पदं समूढवस्य मागुं सुरे नान् पदवीः कवीनां प्रजर्विप्राणां महिषो मृगाणां क्षेरौर्ध्रागस्वधिर्वरागुं सोमः पवित्रमध्ये तिरेभन्नो प्रचेतसे भीषष्टवाजदभ्यसे भोजे वशद्दवगुं हरते रुद्रस्तस्मै रुद्राय नमो अस्तु अर्चना शिखाये वशं साधने कवचान् दृष्ट्वात्रे नेत्रत्रयोः सर्वकर्त्वात्रे हस्त्रावट् भूर्भुवस्वरोमिति दिग्विमोकः वागर्थादिव संवृत्तो वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ ॐ वामदेवाय नमः समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि वेदधारणं शुद्धाचमं समर्पयामि रुद्राय नमः इति आभरणात् समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः इत्यक्षरात् समर्पयामि बलविकरणाय नमः पुष्पं बिल्वदलं समर्पयामि ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्चाच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् ॐ शिवाय नमः महेश्वराय नमः शम्भवे नमः विनागिने नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कवर्धिने नमः नीललोहिताय नमः शङ्कराय नमः शूलवारे नमः खट्वांगिने नमः विष्णुवल्लभाय नमः शपिष्ठाय नमः अंबिकानाथाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः त्रिलोकेशाय नमः शतिकण्ठाय नमः शिवप्रियाय नमः उग्राय नमः कपालिने नमः कामारये नमः अंधकासुरसूदराय नमः गंगाधराय नमः ॐ शिवाय नमो नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि बलाय नमः चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्षां चंद्रशेखर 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 शिवाय गुरवे नमः शिवाय गुरवे नमः शिवाय गुरवे नमः
ऐकरूपदेहधारिणे नमः मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपानिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहरुच्चयालवे नमः शिवाय अक्षिपालवेदपूततालवे नमः शिवाय आरवर्षिभाषिने नमः शिवाय एकमिल्वदानतोऽपि तोषिने नमः शिवाय नैकजन्मपापजालशोषिने नमः शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यधारिणे नमः शिवाय शर्वरीशधारिणे कपालिने नमः शिवाय पाहि मामुमाज्ञमनोज्ञदाह्यते नमः शिवाय पाहि मामुमामनोज्ञदेहते नमः शिवाय देहि मे वरं सिताद्रिगेहते नमः शिवाय मोहितर्षिकामिने समूहते नमः शिवाय स्वेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गया तरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अंगजारये कुरे कुरंगते नमः शिवाय जगदीश्वरी परमेश्वरी त्रिपुर सुंदरी ओम शक्ति श्री शक्ति आदि पराशक्ति ओम शक्ति श्री शक्ति आदि पराशक्ति प्रिय शक्ति क्रिया शक्ति आदि शक्ति नीवे प्रिय शक्ति क्रिया शक्ति आदि शक्ति नीवे शिवे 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 वरागरा शिवे जगदीश्वरी परमेश्वरी त्रिपुर सुंदरी जगदीश्वरी परमेश्वरी त्रिपुर सुंदरी त्रिपुर सुंदरी त्रिपुर सुंदरी राजाधिराजाय प्रसव्यसाहे नमो श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु वीराय वै श्रवणाय महाराजाय नमः योपां पुष्पं वेद पुष्पवाजतमम् आयतनवान् भवति य एवं वेद यो वावनं वेद आयतनवान् भवति अपामाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापति ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सु परो अधैतं विष्णवे चरुण्यर्वपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मीः प्रचोदयात् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवोद्भवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधराय नमः सर्वभूतनमनाय नमो मनोन्मनाय अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः एभ्यः सर्वशर्वेभ्यो समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो
योपां पुष्पं वेद पुष्पवा वेद यो अपामं विष्णवे चरुन्नर्वपति यज्ञो वै विष्णुः यज्ञ एवां ततः प्रतिष्ठति सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवोद्भवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः एभ्यः सर्वशर्वे मयैकरूपदेहधारिणे नमः मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवे नमः शिवाय दक्षपानिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहरुच्चयालवे नमः शिवाय अक्षिपालवेदपूततालवे नमः शिवाय दारवर्षिभाषिने नमः शिवाय एकमिल्वदानतोऽपि तोषिने नमः शिवाय नैकजन्म पापजालशोषिने नमः शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यधारिणे नमः शिवाय शर्वरीशधारिणे कपालिने नमः शिवाय पाहि मामुमाज्ञमनोज्ञदायते नमः शिवाय पाहि मामुमाज्ञनो पाहि मामुमामनोज्ञदेहते नमः शिवाय देहि मे वरं सिताद्रिगेहते नमः शिवाय मोहितर्षिकामिने समूहते नमः शिवाय स्वेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गया तरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारये कुरे कुरङ्गते नमः शिवाय ईतक्षस्थाय नमः ओं लङ्कापुरविदाहकाय नमः ओं सुग्रीवसचिवाय नमः ओं धीराय नमः ओं शूराय नमः ओं दैत्यकुलान्तकाय नमः ओं सुरार्चिताय नमः ओं महातेजसे नमः ओं रामचूडामणिप्रदाय नमः ओं कामरूपिणे नमः ओं पिङ्गलाक्षाय नमः ओं वार्ध्यमैनाकपूजिताय नमः ओं कबलीकृतमार्ताण्डमण्डलाय नमः ओं विजितेन्द्रियाय नमः ओं रामसुग्रीवसन्धात्रे नमः ओं महारावणमर्दनाय नमः ओं स्फटिकाभाय नमः ओं वागधीशाय नमः ओं नवव्याकृतिपण्डिताय नमः ओं चतुर्बाहवे नमः ओं दीनबान्धवे नमः ओं महात्मने नमः ओं भक्तवत्सलाय नमः ओं संजीवननगाहर्त्रे नमः ओं शुचये नमः ओं वाग्ने नमः ओं दृढव्रताय नमः ओं कालनेमिप्रमथनाय नमः ओं हरिमर्कटमर्कटाय नमः ओं दान्ताय नमः ओं शान्ताय नमः ओं प्रसन्नात्मने नमः ओं शतकण्ठमदापहृते नमः ओं योगिने नमः ओं रामकथालोलाय नमः ओं सीतान्वेषणपण्डिताय नमः ओं वज्रदंष्ट्राय नमः ओं वज्रनखाय नमः ఓం శివాయ నమో నమః నానావిధపరిమళపత్రపుష్పాక్షతాని సమర్పయామి బలాయ నమః चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्षावान् चन्द्रशेखर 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 वनस्पत्युर्भवेर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां श्री सीतारामलक्ष्मणभरतशत्रुघ्नः हनुमद्देवताभ्यो नमः धूपमाघ्रापयामि प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरे शुद्ध
ఆచమనీయం సమర్పయామి నైవేద్యం. ఓం భూర్భువః కొబ్బరికాయ కావాలి. భర్గో దేవస్తు ధీమహి అమృతమస్తు. ఓం అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः శ్రీ సీతారామలక్ష్మణభరతశత్రుఘ్న హనుమద్దేవతాభ్యో నమః. దివ్యమంగళనీరాజనం దర్శయామి శుద్ధ ఆచమనీయం సమర్పయామి నమస్కరోమి. హర నమః పార్వతీపతయే హర హర మహాదేవ. రాజా రామచంద్ర మహారాజ్ కీ జై. రాజా రామచంద్ర మహారాజ్ की, सीतामाई की, पवनसुत हनुमान की. ओं दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचंद्रः प्रचोदयात्. आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्. ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा. शिवो मे अस्तु सदा शिवों अनेन यथाशक्ति पूजनेन भगवान् सर्वात्मकः सर्वं श्री. आयतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रजयदाहिने नमो वयं वै श्रवणाय कामेश्वरो वै प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि विश्वानावे वसिन्धं अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं वारयानव्यो अस्मात् स्वस्ति भिरति दुर्गानि विश्वा ऊश्च पृथ्वी बहुला न उर्वी भवातोकायतनयायुषय्योः विश्वादिनो दुर्गः जातवेदः सिंहन्यनावादुरिदानि परुषि अग्ने अत्रिवन्मनसा गुणानोऽस्माकं बोध्यविदानमूनाम् वृतनाजितकुंसहमानमुग्रमग्निकुम्भुवेव परमाच्छतस्तात् स नः परुषदति दुर्गानि विश्वा स्वभ्यं च सौभगवायजस्व गोभिर्जुष्टमयि जानुषक्तं तवेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकयमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् देवसुरासुरभूषितलिङ्गं पणिपतिवेशितशोभितलिङ्गं అనసూయా తనయా దత్తాత్రేయ సుతదేశీ సౌభాగ్యవాఢవిసి మరతా ప్రేతాసి జీవవిసి సత్వరుదానాదేశి తారి సదయ ఉద్ధరి గురురాయ అనసూయా గురురాయ ఉద్ధరి గురురాయ. भवता जनता सुहिता भविता निजबोध विचारण चारुमते कलयेश्वर जीव विवेक विदं भवशंकर देशिक मे शरणं भवशंकर देशिक मे शरणं भव एव भवान् इति मे नितरां समजायत चेतसि कौतुकिता मे शरणं भवशंकर देशिक मे शरणं
సుకృతేధికృతే బహుధా భవతో భవితా సమదర్శనలాలసతా అతిదీనమిమం కరుణా అతిదీనమిమం పరిపాలయ శరణం జగతీమవితుం కలితాకృతయో విచరంతి మహాం భవశంకరదేశిక మే శరణం భవశంకరదేశిక శంకరం అపార కరుణా సింధుం జ్ఞానదం శాంతరూపిణం శేఖర గురుం ప్రణమామి ముదాన్వహం. చూశారు కదండి స్వామివారికి అర్చనలు అభిషేకాలు ఎంత చక్కగా జరిగాయో. రుద్రపారాయణంతో అర్చనలు అభిషేకాలన్నీ కూడా చాలా చక్కగా జరిగాయి. స్వామివారు చాలా ప్రసన్నంగా, చాలా చూడటానికి కన్నుల విందుగా కనిపిస్తూ ఉన్నారు స్వామివారి అలంకరణలో. నిజంగా ఇప్పుడు గురువుగారు ఇద్దరు చెప్పినట్టుగా చాలా ప్రశాంతంగా, నేను దాదాపు ఒక 2 నుంచి 3 గంటల పాటు అలా అర్చనలు అభిషేకాలు అన్నీ జరుగుతున్నంతసేపు అలా ప్రశాంతంగా కూర్చొని ఉన్నాను. నాకు నిజంగా చాలా వచ్చినప్పటికీ, ఆలయంలో ప్రవేశించినప్పటికీ తర్వాత ఈ 2 గంటల సమయం తర్వాత నాకే అర్థమైంది నిజంగా చాలా ప్రశాంతంగా, చాలా మనశ్శాంతిగా అనిపిస్తోంది. ఆలయం నిజంగా చూడటానికి చిన్నది పెద్దది అనేది విషయం కాదండి, ఆడంబరంగా హట్టహాసంగా ఉంది అనేది విషయం కాదండి. ఇక్కడ ఎంతటి మహత్యం ఉంది, స్వామివారి అనుగ్రహం మనకు ఎంత లభిస్తుందో అంత మనం పోగు చేసుకొని వెళ్ళాలి అనే ఉద్దేశంతో మనం ఆలయంలో కనుక ఉంటే స్వామివారు రెడీగా ఉన్నారండి మనందరికీ ఆయన అనుగ్రహాన్ని ప్రసాదించడం కోసం. అయితే విశేషంగా ఇక్కడ మనకి గురువుగారు వాళ్ళు చెప్పినట్టుగా మనకు హనుమంతుడు, రావి చెట్టు ఈ 2 కలిపి కనుక మనము 11 కానీ 9 కానీ ప్రదక్షిణలు చేస్తే మనము హనుమంతుల వారికి సంబంధించి హనుమాన్ చాలీసా కానివ్వండి, హనుమత్ మంత్రము నామము ఏదైనా కానివ్వండి, అలా నామస్మరణ చేసుకుంటూ కనుక మనం ఆ ప్రదక్షిణలు చేస్తే మనకున్న నవగ్రహ దోషాలన్నీ కూడా తొలగిపోతాయి. అదేవిధంగా మన మనసులో ఏదైనా సంకల్పం చెప్పుకొని కనుక మనం ప్రదక్షిణలు చేస్తే మన మనసులో ఉన్న కోరిక నెరవేరుతుంది. అంతేకాకుండా శ్రీ ఓంకారేశ్వర స్వామి, రాజరాజేశ్వరి సహిత ఓంకారేశ్వర స్వామి ఆలయం చుట్టూతా కూడా 5 ప్రదక్షిణలు కనుక చేస్తే మన మనసులో ఉన్న సంకల్పం ఏదైనా కూడా నెరవేరుతుంది. నిజంగా అంతటి మహత్యం ఉన్న ఈ ఆలయములో ఉన్న స్వామివారి యొక్క అనుగ్రహం మాతో పాటు మీ అందరిపైన కూడా ఉండాలని ఆశిస్తూ సెలవు. నమస్కారం. And for more videos, Please subscribe to iDream channel. Subscribe to iDream Media. Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream ki iDream team andarki huge congratulations. ప్లీజ్ సబ్స్క్రైబ్ iDream మీడియా. Please subscribe to iDream. సబ్స్క్రైబ్ iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ను సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.